बोलिए गजानंद भगवान की जय। ओम गं गणपतये नमः। आह्वाहयामि पूजयामि। ओम गं गणपतये नमः। प्रतिष्ठापूर्वकम् आसनं समर्पयामि। ओम गं गणपतये नमः। अर्घ्यं पाद्यम् आचमनीयं जलं समर्पयामि। ओम गं गणपतये नमः। मिलित पंचामृत स्नानं समर्पयामि। ओम गं गणपतये नमः। शुद्धोदक स्नानं समर्पयामि। ओम गं गणपतये नमः। वस्त्रं समर्पयामि। आचमनीयं जलं समर्पयामि। ओम गं गणपतये नमः। यज्ञोपवीतं समर्पयामि। आचमनीयं जलं समर्पयामि। ओम गं गणपतये नमः। चन्दनं समर्पयामि। ओम गं गणपतये नमः। रोली समर्पयामि। ओम गं गणपतये नमः। अक्षतान् समर्पयामि। ओम गं गणपतये नमः। पुष्पमालिकां समर्पयामि। ओम गं गणपतये नमः। दूर्वाङ्कुरान् समर्पयामि। ओम गं गणपतये नमः। सिन्दूरं समर्पयामि। ओम गं गणपतये नमः। धूपम् आघ्रापयामि। ओम गं गणपतये नमः। दीपं दर्शयामि। हस्तौ प्रक्षालनम्। ओम गं गणपतये नमः। नैवेद्यं निवेदयामि। आचमनीयं जलं समर्पयामि। ओम गं गणपतये नमः। ऋतुफलानि समर्पयामि। आचमनीयं जलं समर्पयामि। ओम गं गणपतये नमः। ताम्बूलं समर्पयामि। ओम गं गणपतये नमः। दक्षिणां समर्पयामि। ओम गं गणपतये नमः। पुष्पाञ्जलिं समर्पयामि। ओम गं गणपतये नमः। प्रदक्षिणां समर्पयामि। ओम गं गणपतये नमः। प्रार्थनापूर्वकं नमस्कारं समर्पयामि। प्रार्थनां कुर्यात्।